श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। 10వ అధ్యాయం 17వ శ్లోకం. తస్యా పతత ఏవాషు तस्यापतत एवाशु ఖడ్గం చిచ్ఛేద చండికా खड्गं चिच्छेदचण्डिका ధనుర్ముక్తైశ్చితైర్బాణైః धनुर्मुक्तैः చర్మచార్కకరామలం चर्मचार्ककरामलम् తస్యా పతత ఏవాషు तस्यापतत एवाशु ఖడ్గం చిచ్ఛేద చండికా खड्गं चिच्छेदचण्डिका ధనుర్ముక్తైశ్చితైర్బాణైః धनुर्मुक्तैः చర్మచార్కకరామలం चर्मचार्ककरामलम् తస్యా పతత ఏవాషు ఖడ్గం చిచ్ఛేద చండికా तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका ధనుర్ముక్తైశ్చితైర్బాణైశ్చర్మచార్కకరామలం धनुर्मुक्तैश्चितैर्बाणैश्चर्मचार्ककरामलम् తస్యా పతత ఏవాషు ఖడ్గం చిచ్ఛేద చండికా तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका ధనుర్ముక్తైశ్చితైర్బాణైశ్చర్మచార్కకరామలం धनुर्मुक्तैश्चितैर्बाणैश्चर्मचार्ककरामलम् తస్యా పతత ఏవాషు ఖడ్గం చిచ్ఛేద చండికా ధనుర్ముక్తైశ్చితైర్బాణైశ్చర్మచార్కకరామలం तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैश्चितैर्बाणैश्चर्मचार्ककरामलम् तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैश्चितैर्बाणैश्चर्मचार्ककरामलम् అశ్వాంశ్చ పాతయామాస अश्वांश्च पादयामास రథం సారథినా సహ रथं सारथिना सह హతాశ్వస్స తదా దైత్యః अथाश्वसददा दैत्यः ఛిన్నధన్వా విసారథిః छिन्नधन्वा विसारथिः
अश्वांश्च पातयामास अश्वांश्च पादयामास अश्वांश्च पादयामास रथं सारथिना सह रथं सारथिना सह रथं सारथिना सह हताश्वः स तदा दैत्यः अताश्वस्य दत्ता दैत्यः अताश्वस्य दत्ता दैत्यः स तदा दैत्यः सत्तदा दैत्यः सत्तदा दैत्यः छिन्नधन्वा विसारथिः छिन्नधन्वा विसारथिः छिन्नधन्वा विसारथिः अश्वाश्च पातयामास रथं सारथिना सह अश्वाश्च पादयामास रथं सारथिना सह अश्वाश्च पादयामास रथं सारथिना सह हताश्वः स तदा दैत्यश्चिन्नधन्वा विसारथिः अताश्वस्य ददा दैत्यश्चिन्नधन्वा विसारथिः अताश्वस्य ददा दैत्यश्चिन्नधन्वा विसारथिः अश्वाश्च पातयामास रथं सारथिना सह अश्वाश्च पादयामास रथं सारथिना सह अश्वाश्च पादयामास रथं सारथिना सह हताश्वः स तदा दैत्यश्चिन्नधन्वा विसारथिः अताश्वस्य तदा दैत्यश्चिन्नधन्वा विहारतिः अताश्वस्य तदा दैत्यश्चिन्नधन्वा विहारतिः अश्वाश्च पातयामास रथं सारथिना सह हताश्वः स तदा दैत्यश्चिन्नधन्वा विसारथिः अश्वाश्च पादयामास रथं सारथिना सह अताश्वस्य तदा दैत्यश्चिन्नधन्वा विसारथिः अश्वाश्च पादयामास रथं सारथिना सह अताश्वस्य तदा दैत्यश्चिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरम् जग्राहमुद्गरं घोरं जग्राहमुद्गरं घोरम् अम्बिकानिधनोद्यतः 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 चिच्छेदापततस्तस्य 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 मुद्गरं निशितैः शरैः मुद्गरं निशितैः शरैः मुद्गरं निशितैः शरैः जग्राहमुद्गरं घोरम् जग्राहमुद्गरं घोरं जग्राहमुद्गरं घोरम् अम्बिकानिधनोद्यतः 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 चिच्छेदापततस्तस्य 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 मुद्गरं निशितैः शरैः मुद्गरं निशितैः शरैः मुद्गरं निशितैः शरैः जग्राहमुद्गरं घोरमम्बिकानिधनोद्यतः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः
जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्ताम् तथापि शोभ्यतावत्ताम् तथापि शोभ्यतावत्ताम् मुष्टिमुद्यम्य वेगवान् मुष्टिमुद्यम्य वेगवान् मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास समुष्टिं पातयामास समुष्टिं पातयामास हृदये दैत्यपुङ्गवः हृतये दैत्यपुङ्गवः हृतये दैत्यपुङ्गवः तथापि सोऽभ्यधावत्ताम् तथापि शोभ्यतावत्ताम् तथापि शोभ्यतावत्ताम् मुष्टिमुद्यम्य वेगवान् मुष्टिमुद्यम्य वेगवान् मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास समुष्टिं पातयामास समुष्टिं पातयामास हृदये दैत्यपुङ्गवः हृदये दैत्यपुङ्गवः हृदये दैत्यपुङ्गवः तथापि सोऽभ्यधावत्ताम् मुष्टिमुद्यम्य वेगवान् तथापि शोभ्यतावत्ताम् मुष्टिमुद्यम्य वेगवान् तथापि शोभ्यतावत्ताम् मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः समुष्टिं पातयामास हृदये दैत्यपुङ्गवः समुष्टिं पातयामास हृदये दैत्यपुङ्गवः तथापि सोऽभ्यधावत्ताम् मुष्टिमुद्यम्य वेगवान् तथापि शोभ्यधावत्ताम् मुष्टिमुद्यम्य वेगवान् तथापि शोभ्यधावत्ताम् मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः समुष्टिं पातयामास हृदये दैत्यपुङ्गवः समुष्टिं पातयामास हृदये दैत्यपुङ्गवः
तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पादयामास हृदये दैत्यपुङ्गवः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पादयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी देव्यास्तं चापि सा देवी देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलेनोरस्य ताडयते तलेनोरस्य ताडयते तलप्रहाराभिहतः तलः प्रहाराभिहतः तलः இங்க प्रहाराभिहतः तलप्रहाराभिहतः इफ வேண்டாம் ஓ சரிண்ணா ஓகேண்ணா तलप्रहाराभिहतः तलप्रहाराभिहतः निपपातमहीतले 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 देव्यास्तं चापि सा देवी देव्यास्तं चापि सा देवी देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलेनोरस्य ताडयत् तलेनोरस्य ताडयत् तलप्रहाराभिहतः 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 निपपातमहीतले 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 देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले तलप्रहाराभिहतो निपपातमहीतले तलप्रहाराभिहतो निपपातमहीतले देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले तलप्रहाराभिहतो निपपातमहीतले तलप्रहाराभिहतो निपपातमहीतले देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले सदैत्यराजः सहसा तदैत्यराजः सहसा
सदैत्यराजः सहसा पुनरेव तथोत्थितः पुनरेव ततोत्थितः पुनरेव ततोत्थितः उत्पत्य च प्रगृह्योच्चैः उत्पत्य च प्रगृह्योच्चैः उत्पत्य च प्रगृह्योच्चैः देवीं गगनमास्थितः देवीं गगनमास्थितः देवीं गगनमास्थितः सदैत्यराजः सहसा सदैत्यराजः सहसा सदैत्यराजः सहसा पुनरेव तथोत्थितः पुनरेव ततोत्थितः पुनरेव ततोत्थितः उत्पत्य च प्रगृह्योच्चैः उत्पत्य च प्रगृह्योच्चैः उत्पत्य च प्रगृह्योच्चैः देवीं गगनमास्थितः देवीं गगनमास्थितः देवीं गगनमास्थितः सदैत्यराजः सहसा पुनरेव तथोत्थितः सदैत्यराजः सहसा पुनरेव ततोत्थितः सदैत्यराजः सहसा पुनरेव ततोत्थितः उत्पत्य च प्रगृह्योच्चैः देवीं गगनमास्थितः उत्पत्य च प्रगृह्योच्चैः देवीं गगनमास्थितः उत्पत्य च प्रगृह्योच्चैः देवीं गगनमास्थितः सदैत्यराजः सहसा पुनरेव तथोत्थितः सदैत्यराजः सहसा पुनरेव ततोत्थितः सदैत्यराजः सहसा पुनरेव ततोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः सदैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः सदैत्यराजः सहसा पुनरेव ततोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः सदैत्यराजः सहसा पुनरेव ततोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं इशु वेണ്ട उत्पत्य च प्रगृह्यो प्रगृह्योच्चैर् उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा तत्रापि सा निराधारा तत्रापि सा निराधारा युयुधे तेन चण्डिका युयुधे तेन चण्डिका युयुधे तेन चण्डिका तत्रापि सा निराधारा तत्रापि सा निराधारा तत्रापि सा निराधारा युयुधे तेन चण्डिका युयुधे तेन चण्डिका युयुधे तेन चण्डिका तत्रापि सा निराधारा युयुधे तेन चण्डिका तत्रापि सा निराधारा युयुधे तेन चण्डिका तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धं
नियुद्धं खे तदा दैत्यः नियुद्धं के तदा दैत्यः नियुद्धं के तदा दैत्यः चण्डिका च परस्परम् चण्डिका च परस्परं चण्डिका च परस्परं चक्रतुः प्रथमं सिद्ध चक्रतुः प्रथमं सिद्ध चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकम् मुनिविस्मयकारकं मुनिविस्मयकारकं नियुद्धं खे तदा दैत्यः नियुद्धं के तदा दैत्यः नियुद्धं के तदा दैत्यः चण्डिका च परस्परम् चण्डिका च परस्परं चण्डिका च परस्परं चक्रतुः प्रथमं सिद्ध चक्रतुः प्रथमं सिद्ध चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकम् मुनिविस्मयकारकं मुनिविस्मयकारकं नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परम् नियुद्धं के तदा खे आयतु ಸ್ವಲ್ಪ दैत्यश्चण्डिका नियुद्धं खे नियुद्धं खे तथा दैत्यश्चण्डिका च परस्परं नियुद्धं खे तथा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकम् चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकं चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकम् नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परम् नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परम् चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकम् चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकं चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकम् नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परम् चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकम् नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकम् नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकम् இந்த ஸ்லோகங்களை சொல்லிடுறேன் तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैः शितैर्बाणैश्चर्मचार्ककरामलम् अश्वांश्च पातयामास रथं सारथिना सह हताश्वः स तदा दैत्यश्छिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरमम्बिकानिधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपात महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः
तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकम् वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे